ॐ अथ पितृस्तोत्रम् अर्चितानां मूर्तानां पितॄणां दीप्यतेजसां नमस्यामि सदा तेषां ध्यानिनां दिव्यचक्षुषाम् इन्द्रादीनां च नेतारौ दक्षमारीचयोस्तथा सप्तर्षीणां तथा नेषां तान् नमस्यामि कामदाम् मनवादीनां च नेतारः सूर्याचन्द्रमसोस्तथा तान् नमस्याम्यहं सर्वान् पितॄन्नप्युदधावपि नक्षत्राणां ग्रहाणां च वायव्यग्न्योर्नवस्तथा द्यावा पृथिवीव्योश्च तथा नमस्यामि कृताञ्जलिः देवऋषीणां जनित्रिश्च सर्वलोकन् नमस्कृतान् अक्षयस्य सदा दातून् नमस्येऽहं कृताञ्जलिः प्रजापते कश्यपाय सोमाय वरुणाय च योगेश्वरेभ्यश्च सदा नमस्यामि कृताञ्जलिः नमो गणेभ्यः सप्तभ्यस्तथा लोकेषु सप्तसु स्वयंभुवे नमस्यामि ब्रह्मणे योगचक्षुषे सोमाधारान् पितृगणान् योगमूर्तिधरास्तथा नमस्यामि तथा सोमं पितरं जगतामहम् अग्निरूपांस्तथैवान्यान् नमस्यामि पितरन्नहम् अग्निशोममयं विश्वं यत एतदशेषतः ये तु तेजसी ये चेते सोमसूर्याग्निमूर्तयः जगत्स्वरूपिणश्चैव तथा ब्रह्मस्वरूपिणः तेभ्यो अखिलेभ्यो योगिभ्यः पितृभ्यो यथा मनसः नमो नमो नमस्ते अस्तु प्रसीदन्तु स्वधा भुजः इति पितृस्तोत्रं सम्पूर्णम्।